ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरतवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनत्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानाम् अतिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धन्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्दनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्दः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्मसंसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्दं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यंश्चायजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप्तदा देवो भगवान् देवकीस्तः। अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः तसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमं। केशवः पादु मे पादो जङ्घे नारायणो मम माधवो मे गतिं पादु गोविन्दो गुह्यमेव च। नाभिं विष्णुस्तु मे पादो जडलं मधुसूदनः पुरस्तिविक्रमः पादो हृदयं पातु वामनः। श्रीधरः पातु मे कण्ठं ऋषिकेशो मुखं मम पद्मनाभस्तु नगने शिरो दामोदरो मम। एवमेतानि नामानि जपकाले विशेषतः विन्यसेदात्मरक्षार्थं सर्वमङ्गलसिद्धये। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप्छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमान्नारायणो देवता अमृतांशोद्भवो वानिरतिबीजं देवकीनन्दनस्रष्टेति शक्तिः। उद्भवः क्षोभणो देवगिरिपरमो मन्त्रः शङ्खभृन्दन्दकी चक्रीति कीलकं शार्ङ्गधन्वागदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभेदिनेत्रं सामासामगः सामीति कवचम् आनन्दं परब्रह्मेति कोटिः ऋतुसुदर्शनः कालीति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे समस्तपापक्षयार्थे दिपे विनियोगः। क्षीरोधन्वत्प्रदेशे शिशुमणिविलसत्सैकतैर्मौक्तिकानां मालाक्लुप्तासनस्थैः स्फटिकमणिनिभैः मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदाशङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्वीतसुरलश्चन्द्रसूर्यौ च नेत्रे कर्णाभाषाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्धस्तं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भोभयहरं सर्वलोकैकनाथम्।
मेघश्यामं पीतकोशेजमासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायाजां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुजश्याममागताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ओं नमो भगवते वासुदेवाय। ओं विश्वस्मै नमः। ओं विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरगेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारदं खपपुः श्रीमान् केशवः पुरुषोत्तमः सर्वस्सर्वशिवस्थाणुर्बोधादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यपुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेजो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनस्त्वष्टास्तविष्टस्तविरो ध्रुवः अग्राह्यः शाश्वतकृष्णो रोहिताक्षप्रदर्दनः प्रभूतश्रिककुर्धामा पवित्रं मङ्गलं परम् ईशानप्राणदः प्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धिः सर्वादिरच्युतः उषाकपिरमेजात्मा सर्वयोगविनिसृतः वसुर्वसुवनः सत्यः समात्मा संहितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरो बभ्रुर्विषयो निश्चिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्वाणुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षकृता चतुरात्मा चतुर्व्यूहः चतुर्दंश्रुश्चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदानिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघश्चिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा जोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमानमेयात्मा महाद्रिदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धस्वरानन्दो गोविन्दो गोपिदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपाः पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विसृतात्मा सुरारिः गुरुतमो धामा सत्यसत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान्याजो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्भ्रमर्दनः अहः संवर्तको वह्निः अनिरोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वधृक् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नन्नारायणो नरः असङ्ख्येजो प्रमेयात्मा विशिष्टशिष्टकृष्युचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धितः सिद्धिसाधनः वृषाहे वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तस्तुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिपिष्टप्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो कुन्द्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुसुरेश्वरः औषधं जगदस्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्दः कामः कामप्रदप्रभुः युगादिकृद्युगापर्तो नैकमायो महाशनः अदृश्योऽव्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टोऽभिशिष्टशिष्टेष्टशिखण्डी नखुशोपुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्गो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणः
शास्तारः शूरः शौरिर्जनेश्वरः अनुकूलश्च तावर्तः पत्नी पत्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महद्विरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलश्चरभो भीमस्तमयज्ञो हरिहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परध्य परमस्पष्टतुष्टपुष्टशुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयोनेयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविधुत्तमः वैकुण्ठपुरुषः प्राणः प्राणदप्पणवपृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूद्धर्मयूपो महामुखः नक्षत्रिणे परिनक्षत्री क्षमः क्षामः समीहनः एकैज्यो महेज्यश्चाकृतुस्सत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारिणः स्वापनस्वपशो व्यापी नैकात्मनैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मकृद्धर्मे सतसक्षतमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कतरक्षणः गभस्थिरेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवविद्गुरुः उत्तरो गोपतिर्गोक्ता ज्ञानगम्यः पुरातनः शरीरभूतवृद्धोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरिजित्पुरुषोत्तमः विनयोजयस्य च सन्दो दाशार्हः सात्वतां गतिः जीवो विनीता साक्षी मुकुन्दोपितविक्रमः अम्भो निधिरनन्दात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्योचितामित्रप्रमोदनः आनन्दो नन्दनोनन्दः सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्दकृते महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गगनो गुप्तचक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गरिसत्तमः सुसन्वाखण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक्सर्वदिग्वासो वाचस्पतिरयो निजः प्रसावासामगस्सामनिर्वाणं भेषजं भिषग सन्न्यासकृच्छमशान्तो निष्ठाशान्तिपरागणं शुभाङ्गशान्तितस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवृत्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिपः श्रीवत्सवक्षः श्रीपासः श्रीपतिः श्रीमताम्बरः श्रीधश्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षुशृङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्णस्तर्वतच्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मतिविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिकाहरिः कामदेवः कामपादः कामीकान्तः कृतागमः अनिर्देश्यपपुर्विष्णुः वीरोनन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यपुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामिनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो धापराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एकोनैकस्वः किं यत्तत्तदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो कृताशीरजलश्चलः अमान्यमानदोपान्यो लोकस्वामीत्लोकधृक्
सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रमृदाम्बरः प्रग्रहो निग्रहो व्यग्रो निगसङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुदन्तस्तुन्दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभः सुलोचनः अर्को वाचसनशृङ्गी जयन्दस्तर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दपर्जन्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतसिद्धः शत्रुजिच्छत्रुतापनः निग्रोदोदुम्बरो श्वत्थश्चाणूरान्दर्शोदनः सहस्रार्चिः सप्तदिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरणघोचिन्यो भयगृग्भयनाशनः अणुर्बृहकृशस्थूलो गुणनिर्गुणो महान् आधृतस्वधृतस्वास्यः प्राग्वंशोंशवर्धनः भारवत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिदातमः अपराजितः सर्वसहो नियन्ता नियमोजमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहोर्हः प्रियकृत्प्रीतिवर्धनः विहाय सहते ज्योतिश्रुतिचरुहुतविग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्दो हुतभोक्ता सुगतोऽनेकजोऽग्रजः अनिर्भिन्नः सदा वर्षी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशरो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिका पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्दो जीवनः पर्यवस्थितः अनन्दरूपो नन्दश्रीर्जितमन्युर्भयापहः चतुरश्रोगभीतात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीसुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारयोधाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवपणः प्रमाणं प्राणनिलयः प्राणभिप्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञपरिजज्ञकृद्यज्ञी यज्ञभोग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादेव च आत्मज्योतिः स्वयं जातो वैघानः समगागिरः देवकीनन्दनः सृष्टा क्षितीशपापनाशनः शङ्खबृन्दन्दके चक्री शार्ङ्गधन्वागदाधरः तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध ॐ नम इति वनमालीकदेशारङ्गे सङ्घे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमालीकदेशारङ्गे सङ्घे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमालीकदेशारङ्गे सङ्घे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वासुदेवोभिरक्षत्वं नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यगिदं शृणुयान् नित्यं निश्चापरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमोत्प्रेहतमानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदरसमर्थस्यात् शूद्रसुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् काम्ये प्रजार्थे चाप्नुयात् प्रजाः भक्तिमान् यस्सदोत्थाय शुचिस्तद्गतमानतः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं जाति प्राधान्यमेव च तदांशकमाप्नोति सेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् वररूपगुणान्वितः रोगार्तो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येतापन्न आपदः दुर्गान्नेतरत्याशो पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तसमन्वितः वासुदेवाश्रयो मृत्यो वासुदेववनागणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते
इमं स्तवमधीजानः श्रद्धाभक्तिसमन्वितः युज्येतात्मसुखक्षान्तिः शीतिस्मृतकीर्तिभिः न क्रोधो न तमाश्चर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौस्सचन्द्रार्कनक्षत्राघं दिशो भूर्मुहोदधिः वासुदेवस्य वीर्येणावतितानि महात्मनः ससुरासरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्यहो क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचारः प्रभवं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभिरच्युतः ऋषयपितरो देव महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्मजा वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुवव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्यैच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरभजं देवं जगतप्रभुं व्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति श्री अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः उत एव न संशयः ॐ नम इति श्रीव्यास उवाच वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नम इति श्रीपार्वत्युवाच केनोपादेन रघुना विष्णोर्नामसहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो श्रीश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्तु नन्दाय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीताः घोरेणव्याधिषु वर्तमानाः संकीर्तनारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति ॐ आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूजो भूजो नमाम्यहम् आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं दुषतां कालदण्डं तं रामचन्द्रं नमाम्यहम् अग्रतपृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानो रक्षेतां रामलक्ष्मणौ सन्नद्धकवदी गड्गी चापमानधरो युवा गच्छन्ममाग्रतो नित्यं रामः पादसलक्ष्मणः नमः कोदण्डहस्ताय सन्धिगतशराय च दण्डिताखिलदैत्याय रामायापन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः अच्युतानन्द गोविन्द नामोच्चारणभेटजात् नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्द गोविन्द विष्णो नारायणामृतारोगान्मे नाशया शेषानाशु धन्वन्तरे हरे अच्युतानन्द गोविन्द विष्णो धन्वन्तरे हरे वासुदेवाखिलान्नस्य रोगान्नाशय नाशय अच्युतानन्द गोविन्द सच्चिदानन्द शाश्वतामच्चेतो रमतां नित्यं दच्चारितृणाम्बुजे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे जले विष्णुस्तरे विष्णुः विष्णुराकाशमुच्यते स्थावरं जङ्गमं विष्णुः सर्वं विष्णुमयं जगत् सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः सत्यं सत्यं पुनः सत्यमुद्धृत्य भुजमुच्यते वेदाशास्त्रं परं नास्ति न दैवं केशवात् परम् शरीरे जर्जरीभूते व्याधिग्रस्ते कळेबरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य पुनः पुनः इदमेकं सनिष्पन्नं ध्येयो नारायणो हरिः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीनारायणागेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि
पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम अन्यथा शरणं नास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महाप्रभो। श्रीकृष्णकमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रास गदा शङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहार्य बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटोनखः नवनीतनवाहारो मुजुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशः त्रिभङ्गी मदनाकृतिः शुभमाघमृताब्देन्दुः गोविन्दो योगिनां पतिः वत्सवाटधरोदन्दो धेनुकासुरमर्दनः थैकतदनावृतो यमणार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामणाकृतिः गोपगोपीश्वरो जोगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिः यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनजलोद्धष्टा गोपालः सर्वपालकः जो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मधुरानादो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकपणे अर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मारी परमपूरुषः मुष्टिकासुरचाणूरमल्लगिद्धविशारदः संसारवैरीकंसारिः मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णां व्यसनकर्षकः शिशुपारशरच्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभावारथोजीं सुभद्रापूर्वजो जिष्णुः भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता वर्गवर्गापतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः काळीयबणमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परब्रह्मवन्नगासनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णनामामृतं नाम परमानन्दकारकं मत्तिभद्रवदोषग्नं परमायुष्यवर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं तिगजन्मनि पठतां शृण्वतां श्रीवाकोटिकोटिगुणं भवेत्। श्रीदेव्युवाच देवदेव महादेव त्रिकालज्ञमहेश्वर करुणाकरदेवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः। ईश्वरोवाच देवि साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्यात् गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेव संसेव्य पणिमाद्यष्टसिद्धिदा किमत्र बहुनोक्तेन देवि प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि तमाहितमना शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तदेवता क्लीं बीजं पदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यासः सगित्यादिप्रकीर्तितः। वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टबलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिगिरि प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शचिं स्वाहां सदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् आदितिं चरितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कापां क्षीरोदरं भवाम् अनुग्रहपदां बुद्धिमनघां गिरिवल्लभामशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि जन्मल्लिकां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिराबिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं
विमलां विश्वजरणीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं विण्डल्लकां वरारोहां यशस्विनीं वसुन्धरावताराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रैणसौम्यां शिवप्रदां नृपमेश्मगदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसनीं देवीं सर्वोपद्रवमारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवपतितां लोकैकदीपाङ्गुरां श्रीमन्नन्दकटाक्षलद्वैवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहत्कमलवासिनि विश्वमातः क्षीरोदये कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये त्रिकालं योजभेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत्यतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियभवाप्नोति दरिद्रः कोटिजन्मसु भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेरैव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रितः भुक्त्वा त्यूपुलान् भोगनस्या सायुज्यमाप्नुयात् प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये पडंस्तु चिन्तयेद्देवीं सर्वाभरणभूषिताम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनेन जं वा मानसं वापराधं विहितमविहितं वा सर्वमेदक्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणतमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महाप्रभु।